अथ श्रीगोपालसहस्रनामस्तोत्रम्। पार्वत्युवाच। कैलासशिखरे रम्ये गौरी पृच्छति शङ्करम्। ब्रह्माण्डाखिलनाथस्त्वम् सृष्टिसंहारकारकः। त्वमेव पूज्यसे लोकैर्ब्रह्म विष्णु सुरादिभिः। नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमाख्यानं जायते मयि शङ्कर। तत्प्राणेश महाप्राज्ञ संशयं छिन्धि मे प्रभो। श्रीमहादेव उवाच। धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे। रहस्यातिरहस्यं च यत्पृच्छसि वरानने। स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि। गोपनीयं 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 प्रयत्नतः। दत्ते च सिद्धिहानिः स्यात् तस्माद्यत्नेन गोपयेत्। इदं रहस्यं परमं पुरुषार्थप्रदायकम्। धनरत्नौघमाणिक्यं तुरंगं च गजादिकं ददाति स्मरणादेव महामोक्षप्रदायकम्। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवः चित्स्वरूपी जनार्दनः। संसारसागरोत्तारकारणाय नृणां सदा श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जिताः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः। वृन्दावनविहाराय गोपालं रूपमुद्वहन्। मुरलीवादनाधारी राधायै प्रीतिमावहन्। अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः। धरणीरूपिणी मातृ यशोदानन्ददायकः। द्वाभ्यां प्रयाचितो नाथो देवक्यां वसुदेवतः। ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरी। जातो वन्यां मुकुन्दोऽपि मुरलीवेदरेचिका। तया सार्धं वचः कृत्वा ततो जातो महीतले। संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम्। एतज्ज्योतिरहं वेद्यं चिन्तयामि सनातनम्। गौरतेजो विनायस्तु श्यामतेजस्तमर्चयेत्। जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे। स ब्रह्मः सुरापि च स्वर्णस्तेयी च पञ्चमः। एतैर्दोषैर्विलिप्येत तेजो भेदान्महीश्वरी। तस्माज्ज्योतिरभूद्वेधा
राधा माधव रूपकम् तस्मादिदं महादेवी गोपालेनैव भाषितम् दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले ततः पृष्टवती राधा संदेह भेदमात्मनः निरञ्जनात् समुत्पन्नं मयाधीतं जगन्मयी श्रीकृष्णेन ततः प्रोक्तं राधायै नारदाय च ततो नारदतः सर्वे विरला वैष्णवा जनाः कलौ जानन्ति देवेशि गोपनीयं प्रयत्नतः शठाय कृपणायाथ दाम्भिकाय सुरेश्वरे ब्रह्महत्यामवाप्नोति तस्माद्यत्नेन गोपयेत्। पाठ करने की विधि। ओम अस्य श्री गोपाल सहस्रनाम स्तोत्र महामंत्रस्य श्री नारद ऋषिः अनुष्टुप् छन्दः श्री गोपालो देवता कामो बीजं मायाशक्तिः चंद्रः कीलकम् श्री कृष्णचंद्र भक्तिरूप फल प्राप्तये श्री गोपाल सहस्रनाम स्तोत्र जपे विनियोगः। अथवा इस प्रकार पाठ करें। ओम ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्री वृंदावन निवासः कीलकम् श्री राधा प्रिय परब्रह्मेति मंत्रः धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। अथ करादिन्यासः। ओम क्लां अंगुष्ठाभ्यां नमः। ओम क्लीं तर्जनीभ्यां नमः। ओम क्लूं मध्यमाभ्यां नमः। ओम क्लैं अनामिकाभ्यां नमः। ओम क्लौं कनिष्ठिकाभ्यां नमः। ओम क्लः करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः। ओम क्लां हृदयाय नमः। ओम क्लीं शिरसे स्वाहा। ओम क्लूं शिखायै वषट्। ओम क्लैं कवचाय हुम्। ओम क्लौं नेत्रत्रयाय बौषट्। ओम क्लः अस्त्राय फट्। अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतंसप्रियम् श्रीवत्साङ्गमुदारकौस्तुभधरम् पीताम्बरं सुन्दरम् गोपीनां नयनोत्पलार्चिततनुं गोपसंहावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे।
अथ सहस्रनाम स्तोत्र प्रारंभ। ओम क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालो सर्ववेदान्तपारगः कृष्णः कमलपत्राक्षः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महीचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः शुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोपः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधि कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलस्वरभूषणः रामो नीलाम्बरो देवो हली दुर्दममर्दनः सहस्राक्षपुरीभेत्ता महामारी विनाशनः शिवः शिवतमो भेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापति रुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः बृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो रामः प्रियश्चञ्चललोचनः रामायणशरीरोऽयं रामो रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयिता राधी राधा चित्तप्रमोदकः राधारतिसुखोपेतः राधा मोहनतत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः राधालिङ्गनसम्मोहः राधानर्तनकौतुकः राधासञ्जातसम्प्रीतो राधाकाम्यफलप्रदः बृन्दापतिः कोशनिधिः कोकशोकविनाशनः चन्द्रापतिः चन्द्रपतिः चण्डकोदण्डभञ्जनः
रामो दाशरथी रामः भृगुवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुभवो भावः काश्यपि हि करुणानिधि कोलाहलो हलीहाली हेली हलधर प्रियः राधामुखाब्जमार्तण्डः भास्करो रवियाबिधुः विधिर्विधाता वरुणो वारुणो वारुणी प्रियः रोहिणी हृदयानन्दो वसुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धबधो मलः नागो नवाम्भो विरुदो वीरः वरदो बली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुरामवचो ग्राही वरग्राही श्रीगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावासतत्त्वज्ञः हुताशनवरप्रदः यमुना वेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वामनो वामनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामबद्धाह्वयी शमी भक्तानुकारी भगवान् केशवो बलधारकः केशिहा मधुहा मोही वृषासुर विघातकः अघासुर विनाशी च पूतना मोक्षदायकः कुब्जा विनोदी भगवान् कंस मृत्युर्महामखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिशुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी मदोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारे साकेतपुरवासवान् चन्द्रावलीपतिः कूलः केशि
कंसबधोमलः माधवो मधुहा माध्वी माध्वीको माधवो विधुः मुञ्जाटवी गाहमानः धेनुकारिर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्त कृपाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा बदनाब्ज मधुव्रतः गोपीरञ्जनदैवज्ञः लीलाकमलपूजितः क्रीडाकमलसन्दोहः गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठी ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुराबल्लभो धुरी भ्रमरः कुन्तली कुन्तीसुतरक्षो महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडबधोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विराधवधकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षः दानवृक्षो महाफलः अंकुशो भूसुरो भावो भ्रामको भामको हरिः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनी महावीरो वनमाला विभूषणः तुलसीदामशोभाढ्यो जालन्धर विनाशनः शूरः सूर्यो मृतण्डश्च भास्करो विश्वपूजितः रविस्तमोहाबह्निश्च बाडवो वडवानलः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महानाथो बृन्दानाथो विरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गंगा च यमुना रूपो
गोदा वेत्रवती तथा कावेरी नर्मदा ताप्ती गण्डकी सरयूस्तथा राजसस्तामसः सत्त्वे सर्वाङ्गी सर्वलोचनः सुधामयोऽमृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः शचीपतिः वंशी वंशधरो लोकः विलोको मोहनाशनः रवरावो रवो रावो बलो बालबलाहकः शिवो रुद्रो नलो नीलो लाङ्गलीलाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषाकपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरः रजकक्षयकारकः कोमलो वारुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफणालयः कामः श्यामः सुखश्रीदः श्रीपतिः श्रीनिधिः कृति हरिर्नारायणो नारो नरोत्तम इषुप्रियः गोपाली चित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरनाश्रयः साधुर्मधुर्विधुर्धाता त्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनीवनाध्यक्षः महावन्द्यो महामुनिः स्यमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयः वर्धनो वर्धनप्रियः वर्धन्यो वर्धनो वर्धे वर्धिष्णुः सुमुखप्रियः वर्धितो वृद्धको वृद्धो बृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बकुष्ठविनाशकः रुक्मिणीहरणः प्रेम प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः श्वः श्रेयसं शिवं भद्रं भावुकं भाविकं शुभम्
शुभात्मकः शुभः शास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाखी वटः पिप्पलकः कृति म्लेच्छः कालकर्ता च यशोदा यश एव च अच्युतः केशवो विष्णुः हरिः सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायणः जानकी वल्लभो रामः विरामो विघ्ननाशनः सह भानुर्महाभानुः वीरबाहुर्महोदधिः समुद्रोऽब्धिरकूपारः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः सदा रामः कृपारामः महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो भव्यो भावि भयापहः पार्वती भाग्यसहितो भर्ता लक्ष्मी विलासवान् विलासे साहसे सर्वे गर्भे गर्भितलोचनः मुरारिर्लोकधर्मज्ञः जीवनो जीवनान्तकः यमो यमादियमनो यामी यामविधायकः वसुली पांसुः पाण्डुरर्जनबल्लभः ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः अम्बुजाक्षो महायज्ञः दक्षः चिन्तामणिः प्रभुः मणिर्दिनमणिश्चैव केदारो वदरीश्रयः वदरीवनसम्प्रीतः व्यासः सत्यवतीसुतः अमरारिनिहन्ता च सुधा सिन्धुविधूदयः चन्द्रो रविः शिवः शूले चक्रे चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वरः चक्रपाणिः कलापूर्णो
वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारः निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मथुरापतिः देवकी गर्भसम्भूतो यशोदावत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञः निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशः पीतवासा वसुदेवप्रियात्मजः नन्दगोपकुमारार्यः नवनीताशनो विभुः पुराणपुरुषः श्रेष्ठः शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्ररथः शार्ङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः वृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमसाहसी बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी पूतनारिर्नृकेसरी पितामहो गुरुः साक्षात् प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीराब्धिशयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यः जगन्मोहनविग्रहः मन्दस्मिताननो गोपो गोपिका परिवेष्टितः फुल्लारविन्दनयनः चाणूरान्ध्रनिषूदनः इन्दीवरदलश्यामो वर्हिवर्हावतंसकः मुरलीनिनदाह्लादः दिव्यमाल्याम्बरावृतः सुकपोलयुगः शुभ्रूयुगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवाञ्शुभलक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः
कलङ्करहितः शुद्धः दुष्टशत्रुनिवर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारीप्रियो दान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधामा तारको मूलकारणम् सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिररिमर्दनः आदितेयप्रियो दैत्यभीकरो यदुशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयः यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिती लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्त प्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकापत्तने स्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्नः पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरतः सर्वधर्मपरायणः आपन्नार्तिप्रशमनः द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः
कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनः वैनतेयरथो जयी अव्याहतबलैश्वर्यसम्पन्नः पूर्णमानसः योगयोगेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिहृत्पङ्कजाभासो योगमाया समन्वितः नादबिन्दुकलातीतश्चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनःप्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः तत्त्वत्रयात्मकोऽव्यक्तः कुण्डलीसमुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दः विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतः गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावृतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो देवानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारश्चोरजारशिखामणिः परञ्ज्योतिः पराकाशः पराभासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनाः पूज्यः भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ताघौघनिकृन्तनः अपारकरुणासिन्धुर्भगवान् भक्ततत्परः
इति श्रीगोपालसहस्रनामस्तोत्रम् सम्पूर्णम्। फलश्रुतिः। गोपालसहस्रनाममाहात्म्यम्। स्मरणात् पापराशेनां खण्डनं मृत्युनाशनम्। वैष्णवानां प्रियकरं महारोगनिवारणं। ब्रह्महत्यासुरापानं परस्त्रीगमनं तथा। परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसंभवम्। सहस्रनामपठनात् सर्वं नश्यति तत्क्षणात्। महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान्। कार्तिक्यां सम्पठेद रात्रौ शतमष्टोत्तरं क्रमात्। पीताम्बरधरो धीमान् सुगन्धैः पुष्पचन्दनैः। पुस्तकं पूजयित्वा तु नैवेद्यादिभिरेव च। राधाध्यानाङ्कितो धीरो वनमालाविभूषितः। शतमष्टोत्तरं देवि पठेन्नाम सहस्रकम्। चैत्रशुक्ले च कृष्णे च कुहूसङ्क्रान्तिवासरे। पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात्। तुलसीमालया युक्तो वैष्णवो भक्तितत्परः। रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे। ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः। पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते। महानिशायां सततं वैष्णवो यः पठेत् सदा। देशान्तर्गता लक्ष्मीः समायाति न संशयः। त्रैलोक्ये च महादेवी सुन्दर्यः काममोहिताः। मुग्धाः स्वयं समायान्ति वैष्णवं च भजन्ति ताः। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात्। गर्भिणी जनयेत् पुत्रं कन्या विन्दति सत्पतिं। राजानो वश्यतां यान्ति किं पुनः क्षुद्रमानवाः। सहस्रनामश्रवणात् पठनात् पूजनात् प्रिये। धारणात् सर्वमाप्नोति वैष्णवो नात्र संशयः। वंशीवटे चान्यवटे तथा पिप्पलकेऽथवा। कदम्बपादपतले गोपालो मूर्तिसन्निधौ। यः पठेद् वैष्णवो नित्यं स याति हरिमन्दिरम्। कृष्णेनोक्तं राधिकायै मया प्रोक्तं तथा शिवे। नारदाय मया प्रोक्तं नारदेन प्रकाशितं। मया तुभ्यं वरारोहे प्रोक्तमेतत् सुदुर्लभम्। गोपनीयं प्रयत्नेन न प्रकाश्यं कथञ्चन। शठाय पापिने चैव लम्पटाय
विशेषतः। न दातव्यं न दातव्यं न दातव्यं कदाचन, देयं शिष्याय शान्ताय विष्णुभक्तिरताय च। गोदान ब्रह्मयज्ञादेर्वाजपेयशतस्य च, अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवम्। मोहनं स्तम्भनं चैव मारणोच्चाटनादिकं, यद्यद्वाञ्छति चित्तेन तत्तत् प्राप्नोति वैष्णवः। एकादश्यां नरः स्नात्वा सुगन्धिद्रव्यतैलकैः, आहारं ब्राह्मणे दत्त्वा दक्षिणां स्वर्णभूषणम्। तत आरम्भकर्तास्य सर्वं प्राप्नोति मानवः, शतावृत्तं सहस्रं च यः पठेद् वैष्णवो जनः। श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्, यद्गृहे पुस्तकं देवि पूजितं चैव तिष्ठति। न मारी न च दुर्भिक्षं नोपसर्गभयं क्वचित्, सर्पाद्या भूतयक्षाद्या नश्यन्ते नात्र संशयः। श्रीगोपालो महादेवी बसेत्तस्य गृहे सदा, गृहे यत्र सहस्रं च नाम्नां तिष्ठति पूजितम्। ॐ तत्सदिति श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे गोपालसहस्रनामस्तोत्रम् सम्पूर्णम्। श्रीराधारमणः कृष्णः गुणरत्नैः सुगुम्फितां, स्वीकृत्येमां मितां मालां स नो विष्णुः प्रसीदतु। श्रीगोपालसहस्रनाम शापविमोचनमहामन्त्रम्। अस्य श्रीगोपालसहस्रनाम शापविमोचनमहामन्त्रस्य वामदेव ऋषिः श्रीगोपालो देवता। पंक्तिः छन्दः। श्री सदाशिववाक्य शापविमोचनार्थं जपे विनियोगः। ऋष्यादिन्यासः। वामदेव ऋषये नमः शिरसि, गोपालदेवतायै नमः हृदये, पंक्तिश्छन्दसे नमः मुखे। सदाशिववाक्य शापविमुक्त्यर्थं नमः सर्वांगे। अथ करादिन्यासः। ॐ ऐं अंगुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ ह्रीं मध्यमाभ्यां नमः। ॐ श्रीं अनामिकाभ्यां नमः। ॐ वामदेवाय कनिष्ठिकाभ्यां नमः। ॐ नमः स्वाहा करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः। ॐ ऐं हृदयाय नमः। ॐ क्लीं शिरसे स्वाहा। ॐ ह्रीं शिखायै वषट्। ॐ
श्रीं कवचाय हुं। ॐ वामदेवाय नेत्रत्रयाय बौषट्। ॐ नमः स्वाहा अस्त्राय फट्। अथ ध्यानम्। ॐ ध्यायेद्देवं गुणातीतं पीतकौशेयवाससं प्रसन्नं चारुवदनं निर्गुणं श्रीपतिं प्रभुम्। मन्त्रः। ॐ ऐं क्लीं ह्रीं श्रीं वामदेवाय नमः स्वाहा। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा।